सद्पति गोत्र सोमनाथ महोदय सहकुटुंबानां आयुष्याभिवृद्धियर्थं सद्पति गोत्र के आर शंकर महोदय सहकुटुंबानां आयुष्याभिवृद्धियर्थं विश्वनाथानुग्रह कटाक्षसिद्धियर्थं महाकार्तीक मास सोमवार महापर्वकाले इंदुवार महापर्वकाले सत्यकाशी भार्गव नामधेयस्य गार्गेय सुगोत्रस्य रामाराव नामधेयस्य गार्गेय सुगोत्रस्य साई किशोर नामधेयस्य गार्गेय सुगोत्रस्य गायत्री नामधेय गार्गेय सुगोत्रायाः गायत्री नामधेयायाः गार्गेय सुगोत्रस्य अयम नामधेयस्य हर्षसुगोत्रस्य मणिकार्गल शर्म नामधेयस्य कौणिक सुगोत्रस्य नरसिंह शर्म नामधेयस्य नैरट्लगोत्रस्य वीरनाघव नामधेयस्य नैरट्लगोत्रायाः अरुणा नामधेयायाः नैरट्लगोत्रायाः वीरनामधेयायाः आत्रेय सुगोत्रस्य वेंकट सुब्बाराव नामधेयस्य आत्रेय सुगोत्रायाः श्री गौरी नामधेयायाः हर्षसुगोत्रस्य पवन कुमार नामधेयस्य हर्षसुगोत्रायाः उषाराणी नामधेयायाः भारद्वाज सुगोत्रस्य गोत्रायाः रामलक्ष्मी नामधेयायाः भारद्वाज सुगोत्रस्य सत्यसाई नामधेयस्य कवचक सुगोत्रस्य यज्ञेश्वर सोमयाजुर नामधेयस्य काष्ठप सुगोत्रस्य सांबशिवराव नामधेयस्य भारद्वाज सुगोत्रस्य वेंकटरमण नामधेयस्य भारद्वाज गोत्रायाः विजयलक्ष्मी नामधेयायाः नागेश्वर गोत्रस्य दिवाकर राव नामधेयस्य भारद्वाज गोत्रस्य रामाराव नामधेयस्य भारद्वाज गोत्रायाः गायत्री नामधेयायाः भारद्वाज गोत्रस्य अप्पल नरसिंहमूर्त नामधेयस्य आत्रेय गोत्रस्य वेंकट सोमयाजुर नामधेयस्य आत्रेय गोत्रस्य गोत्रायाः सुवर्णलता नामधेयायाः मुदुरोलगोत्रस्य सांबशिवराव नामधेयस्य गौण्यसुगोत्रस्य कृष्णकुमार नामधेयस्य जनकलगोत्रस्य गोत्रायाः सीतारत्नं नामधेयायाः भारद्वाजगोत्रस्य भारद्वाजगोत्रस्य विजयकुमार नामधेयस्य भारद्वाजगोत्रायाः भारती नामधेयायाः भारद्वाजसुगोत्रायाः माणिक्याम्बनामधेयायाः कौशिकसुगोत्रस्य विरूपाक्षमूर्तनामधेयस्य सुवर्णसुगोत्रस्य शशधराचार्यनामधेयस्य भारद्वाजसुगोत्रस्य सीतारामूर्तनामधेयस्य काष्ठसुगोत्रस्य श्रीनिवासनामधेयस्य भारद्वाजसुगोत्रस्य आदित्यनामधेयस्य भारद्वाजसुगोत्रस्य राधाकृष्णनामधेयस्य भारद्वाजसुगोत्रायाः त्रिपुरानामधेयायाः भारद्वाज सुगोत्रायाः मीनाक्षी नामधेयायाः भारद्वाज सुगोत्रायाः महालक्ष्मी नामधेयायाः भारद्वाज सुगोत्रस्य मनोज्ञ नामधेयस्य भारद्वाज सुगोत्रस्य अभिज्ञ नामधेयस्य कौणिक सुगोत्रस्य सात्विक नामधेयस्य सात्विक कृष्ण नामधेयस्य भारद्वाज सुगोत्रस्य ललितादित्य नामधेयस्य भारद्वाज सुगोत्रायाः अश्विनी नामधेयायाः शिवगोत्रस्य गोत्रायाः राजलक्ष्मी नामधेयायाः शिवगोत्रस्य सुब्बाराव नामधेयस्य भारद्वाजसुगोत्रस्य वेंकटराय शर्मनामधेयस्य वसिष्ठसुगोत्रस्य एमआरके राजु शर्मनामधेयस्य मैत्रावरणसुगोत्रस्य श्रीनिवासनामधेयस्य गौरवसुगोत्रस्य एलएसएस शर्मनामधेयस्य काष्ठसुगोत्रस्य राधाकृष्णमूर्तनामधेयस्य काष्ठसुगोत्रस्य श्रीनिवासशास्त्रीशर्मनामधेयस्य सहकुटुम्बानां सर्वेषां महाकराणां सपुत्रकानां सपुत्रिकानां सभ्रातृकानां सबान्धवानां सपरिवारानां क्षेमस्थैर्यधैर्यविजयाभय आयुरारोग्यैश्वर्याभिवृद्ध्यर्थम् Thank you.
మీకు వెనక మా వీడియోస్ నచ్చినట్టయితే లైక్ చేయండి, కమెంట్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.